व्रजे प्रसिद्धं नवनीतचौरं गोपाङ्गनानां च दुकूलचौरम् अनेकजन्मार्जितपापचौरं चौराग्रगण्यं पुरुषं नमामि। श्रीराधिकाया हृदयस्य चौरं नवाम्बुदस्यामलकान्तिचौरं पदाश्रितानां च समस्तचौरं चौराग्रगण्यं पुरुषं नमामि। अकिञ्चनीकृत्य पदाश्रितं यः करोति भिक्षुं पदिगेहहीनं केनाप्यहो भीषणचौर ईदृग् दृष्टः श्रुतो वा न जगत्त्रयेऽपि। यदीयनामापि हरत्यशेषं गिरिप्रसारान् अपि पापराशीन् आश्चर्यरूपो ननु चौर ईदृग् दृष्टः श्रुतो वा न मया कदापि। धनं च मानं च तथेन्द्रियाणि प्राणांश्च हृत्वा मम सर्वमेव पलायसे कुत्र धृतोऽद्य चौरा त्वं भक्तिदाम्नासि मया निरद्धः। छिनत्सि घोरं यमपाशबन्धं भिनत्सि भीमं भवपाशबन्धं छिनत्सि सर्वस्य समस्तबन्धं नैवात्मनो भक्तकृतं तु बन्धं। मन्मानसे तामसरासि घोरे कारागृहे दुःखमये निबद्धः लभस्व हे चौरहरे चिराय स्वचौर्यदोषोचितमेव दण्डं। कारागृहे वस सदा हृदीयमृदीये मद्भक्तिपास्य दृढबन्धननिश्चलं सन् त्वां कृष्ण हे प्रलयकोटिशतान्तरेऽपि सर्वस्य चौर्या हृदयान्न हि मोचयामि इति श्रीबिल्वमङ्गलठाकुरविरचितं चौराष्टकं सम्पूर्णम्। हरे कृष्ण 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 हरे हरे।